सर्वेभ्यः नमस्कारः। जयतु भारतं, जयतु संस्कृतं, जयतु संस्कृतं, जयतु भारतम्। अहमद्य प्रकोष्ठे उपविश्य आसं। किं करवाणि, किं करणीयम् एतत् चिन्तयन् एका कथा स्मरणे आगता। अहं भवतां पुरस्तात् तां कथां प्रस्तोतुं प्रयत्नं करिष्ये। एकस्मिन् दिने एकत्र एकस्य गृहे ब्राह्मणभोजनस्य आयोजनम् आसीत्। दूरदूरात् ब्राह्मणाः तत्र समागताः आसन्। सर्वे समागताः। तदा भोजनस्य सिद्धता अपि आसीत्। भोजनसिद्धताकाले यः भोजनं पचति सः आनन्देन अवधानतया भोजनं पचन् आसीत्। इदानीं तत्र आकाशे एकः गरुडः डयनकाले तस्य दोषवशात् अनवधानवशात् एकं मृतसर्पं तत्र मुखात् त्यक्तवान्। सः मृतसर्पः यत्र भोजनं निर्माणं चलति स्म तत्र आगत्य भोजने अपतत्। इदानीं एषः पाचकः तत् अवधानं न कर्तुं शक्तवान्। तद् भोजने तत्र मिश्रितम् अभवत्। तत् भोजनं परिवेषणम् अभवत्। यः परिवेषकः अस्ति सः अपि अवधानं कर्तुं न शक्तवान्। जनाः अपि भोजनं कृतवन्तः, ते अपि अवगन्तुं न शक्तवन्तः। तद् भोजनं कृत्वा सर्वे पीडिताः अभवन्, सर्वे रुग्णाः अभवन्, सर्वे वैद्यालयं गतवन्तः। एतत् सर्वम् एका महिला मार्गे एव सर्वान् वदन्ति स्म। एका महिला एतत् सर्वान् वदन्ती आसीत्। अनन्तरं सा सर्वान् एवं वदन्ती आसीत्। तत्र भोजनगृहे तत्र किमपि अभवत्। सः स्वकीय बुद्ध्या अपि किमपि तत्र विचिन्त्य कामपि कथां सः रचितवती सा। अनन्तरं सर्वान् तत्सर्वं वदन्ती आसीत्। जनाः अपि तस्याः वचनात् ततः एव गृहं प्रति प्रत्यावर्तनं कृतवन्तः। उपरिष्टात् विधाता एतत् सर्वं पश्यन् आसीत्। इदानीं विधाता चिन्तयति, सर्पः न जानाति अधः किं तत्र चलति, अधः पाकं चलति वा न चलति, तत् सर्वं सर्पः एषः गरुडः न जानाति। सः अज्ञात्वा तत् सर्पं तत्र त्यक्तवान्। इदानीं यः पाचकः अस्ति सः पाचकः अपि अवधानं न कृतवान्। यः परिवेषकः अस्ति सः अपि अवधानं न कृतवान्। ये भोजनं कृतवन्तः ते अपि अवधानं न कृतवन्तः। तर्हि दोषः कस्य? तदा सः सूक्ष्मतया अवलोकनं कृतवान्। वस्तुतः एते सर्वम् अज्ञात्वा कृतवन्तः, परन्तु सा महिला ज्ञात्वा सर्वान् एतस्य दोषस्य बृहद् वर्णनं कुर्वन्ती आसीत्। इति कारणतः सम्पूर्णघटनायाः यः दोषः, यत् पापं, तत्सर्वं तस्यै महिलायै तत्र विधात्रा प्रदत्तम् इति कथायाः आशयः। अस्माकं मानवजीवने, अस्माकं समाजे बहुधा एवं भवति यत्र अस्माकं सम्पर्कः एव नास्ति, येन कार्येण सह अस्माकं सम्बन्धः नास्ति, परन्तु वयं पतामः, तत्र वयं हस्तक्षेपं कुर्मः। तेन बहुधा भवति तेषां पाप अस्माकम् उपरि आगच्छति। अतः यत्र अस्माकम् आवश्यकता नास्ति वयं तस्मात् दूरे भवामः। अस्माकं यत् कर्तव्यं तत् कुर्मः, यत् कर्तव्यं नास्ति तत् न कुर्मः इति। सर्वेभ्यः नमो नमः। शुभरात्रिः। पुनर्मिलामः।